शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्ना कुरु प्रजा यो भयन्ना पशुभ्यः। नमः यो नमः यो नमः यो नमः यो नमः या नमः या नमः या नमः या नमः शरणकमलेभ्यो नमः देवेभ्यो नमः ब्राह्मणेभ्यो नमः। आयु प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु। लम्बोदरस्य विघ्नो विघ्ननाशो विनायक केतुर्गणाध्यक्षो बालचन्द्रो गजाननः। दशेतानि नामानि पठे शृणुयादपि आरम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटे चैव विघ्नः जायते।